श्रीमान् वेंकटनाथार्य सुकृतार्की अजयश्री वेदांताचार्यवर्यो मे सन्निधत्तां सदा हृदि सिद्धमा ஆரம்பிக்கலாடி. அது அந்த முதல் செங்கம் ராம ராமேஸ்வரி தெரியுமாது அடியன் செங்கம் ராம ராமேஸ்வரி தெரியும் அடியன். பூஜந்தம் ராம ராமேதி மதுரம் மதுராட்சரம் ஆருஹ்ய கவிதா சாகாம் வந்தே வால்மீகி கோகிலம். அப்புறம் முக்கியமான ஸ்லோகம் यत्र यत्र रघुनाथतीर्थनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमद राक्षसान्तकम्. तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरम् तपस्वी वाग्विदाम्बरम् नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुम् परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरम् श्रुत्वा चैतत् त्रिलोकज्ञो वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत्
प्रहस्तो वाक्यमब्रवीत् प्रहस्तो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव बहवो दुर्लभाश्चैव बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः ये त्वया कीर्तिता गुणाः ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा मुने वक्ष्याम्यहं बुद्ध्वा मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः तैर्युक्तः श्रूयतां नरः तैर्युक्तः श्रूयतां नरः इक्ष्वाकुवंशप्रभवो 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 रामो नाम जनैः श्रुतः रामो नाम जनैः श्रुतः रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो नियतात्मा महावीर्यो नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी द्युतिमान् धृतिमान् वशी द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी बुद्धिमान् नीतिमान् वाग्मी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः श्रीमान् शत्रुनिबर्हणः श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः विपुलांसो महाबाहुः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः कम्बुग्रीवो महाहनुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो महोरस्को महेश्वासो महोरस्को महेश्वासो गूढजत्रुररिन्दमः गूढजत्रोररिन्दमः गूढजत्रोररिन्दमः आजानुबाहुः सुशिराः आजानुबाहुः सुशिराः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः सुललाटः सुविक्रमः सुललाटः सुविक्रमः धन्यस्मि अडी समविभक्ताङ्गः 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 स्निग्धवर्णः प्रतापवान् स्निग्धवर्णः प्रतापवान् स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षो पीनवक्षा विशालाक्षो पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः लक्ष्मीवान् शुभलक्षणः लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च धर्मज्ञः सत्यसन्धश्च धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः प्रजानां च हिते रतः प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः यशस्वी ज्ञानसम्पन्नः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् शुचिर्वश्यः समाधिमान् शुचिर्वश्यः समाधिमान् प्रजापतिसमश्रीमान् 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 दाता रिपुनिषूदनः धाता रिपुरिषूदनः धाता रिपुरिषूदनः रक्षिता जीवलोकस्य रक्षिता जीवलोकस्य रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता धर्मस्य परिरक्षिता धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य रक्षिता स्वस्य धर्मस्य रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता स्वजनस्य च रक्षिता स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो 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 धनुर्वेदे च निष्ठितः
धनुर्वेदे च निष्ठितः धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः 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 स्मृतिमान् प्रतिभानवान् स्मृतिमान् प्रतिभानवान् स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः सर्वलोकप्रियः साधुः सर्वलोकप्रियः साधुः अधीनात्मा विचक्षणः अधीनात्मा विचक्षणः अधीनात्मा विचक्षणः सर्वदाभिगतः सद्भिः सर्वदाभिगतः सद्भिः सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः समुद्र इव सिन्धुभिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव आर्यः सर्वसमश्चैव आर्यः सर्वसमश्चैव सचैकप्रियदर्शनः सदैव प्रियदर्शनः सदैव प्रियदर्शनः सदैव प्रियदर्शनः स च सर्वगुणोपेतः स च सर्वगुणोपेतः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः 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 समुद्र इव गाम्भीर्ये समुद्र इव गाम्भीर्ये समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव धैर्येण हिमवानिव धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये विष्णुना सदृशो वीर्ये विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः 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 कालाग्निसदृशः क्रोधे कालाग्निसदृशः क्रोधे कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः क्षमया पृथिवी समः क्षमया पृथिवी समः धनदेन समस्त्यागे धनधेन समस्त्यागे धनधेन समस्त्यागे सत्ये धर्म इवापरः सत्ये धर्म इवापरः सत्ये धर्म इवापरः मेवं गुणसम्पन्नम् तमेवं गुणसम्पन्नं तमेवं गुणसम्पन्नं रामं सत्यपराक्रमम् रामं सत्यपराक्रमं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं ज्येष्ठं श्रेष्ठगुणैर्युक्तं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रियं दशरथसुतं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतीनां हितैर्युक्तं प्रकृतीनां प्रियैर्युक्तं प्रकृतिप्रियकाम्यया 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 यौवराज्येन संयोक्तुं यौवराज्येन संयोक्तं यौवराज्येन संयोक्तम् ऐच्छत्प्रीत्या महीपतिः ऐच्छत्प्रीत्या महीपतिः ऐच्छत्प्रीत्या महीपतिः तस्याभिषेकसम्भारान् तस्याभिषेकसम्भारान् दृष्ट्वा भार्याथ कैकयी दृष्ट्वा भार्याथ कैकयी दृष्ट्वा भार्याथ कैकयी சொல்லப்போனா 21 இருந்தெல்லாம் உங்களுக்கு பாடமே ஆயிருக்கு இல்லையா? அதனால சந்த சொல்லாட்டாலுமே நீங்களே சொல்ல முடியும் அதெல்லாம் இல்லையா? அதனால நீங்களே சொல்லிக்கோங்க நித்தியமே என்ன.